ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणे भवामः। प्रकरणस्यास्य गतपाठः 28 पाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् 28 पाठे अस्माभिः लोपशाकल्यस्य इति सूत्रं पठितं। समीचीनं। तत्र सूत्रस्य अर्थः दृष्टः। अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः भवति अशिपरे, अशिपरतः लोपः भवति। वा भवति नाम विकल्पेन भवति। तत्र च विकल्पः शाकल्यऋषेः ग्रहणेन सिद्धः। कथञ्च सिद्धः इत्यत्र अस्माभिः तत्र व्याख्यायां भाष्ये उक्तायाः चर्चायाः अनुसारं तत्र काचित् विशिष्टा व्यवस्था ज्ञाता। समीचीनं। नाम तत्र सूत्रकारः तत्र आचार्यस्य नाम तत्तद् आचार्यस्य नामनिर्देशनं पुनः पुनः करोति। तत्तद्देशस्य च नामनिर्देशनं पुनः पुनः करोति। तच्च निर्देशनं तेन निर्देशनेन तद्विषयता गम्यते इति। तत्र आचार्यदेशशीलने च तद्विषयता इति वार्तिकव्याख्यानावसरे इत्थं प्रतिपाद्यते। तच्च प्रामाण्यमादाय अत्र अस्माभिः स्वीकृतं। नाम एषा व्यवस्था तत्तद्देशीयानामेव कृते इति न, परन्तु सा व्यवस्था तत्तदाचार्यस्य तत्तद् देशे प्रचलन्त्याः शब्दविषयिण्याः परिपाट्याः प्रामाण्यवशात् सर्वत्रापि तेषाम् अनुकरणं शब्दविषये क्रियते। अतः शब्दगतव्यवस्थायाम् अयं सार्वत्रिकः अपि विकल्पः समुपस्थितः भवति संस्कृतभाषायाम् अथवा संस्कृतप्रयोगविषये इत्यर्थः। इति अस्माभिः पठितं। ततः उदाहरणानि क्रमशः साधितानि। हर एहि हरयेहि विष्ण इह विष्णविह श्रिया उद्यतः श्रिया युद्यतः गुरा उत्कः गुरा उत्कः इत्यादीनि। तत्र च यलोपपक्षे अथवा वलोपपक्षे हर एहि विष्ण इह श्रिया उद्यतः गुरा उत्कः इत्यादि चतुर्षु प्रयोगेषु स्वरसन्धिः न भवति। कुतः? पूर्वत्रासिद्धम् इति पठितनियमवशात् अथवा अधिकारसूत्रवशात् अत्र यवयोः लोपः एव असिद्धः भवति स्वरसन्धेः दृष्टौ। यतोहि अत्र स्वरसन्धिः यः वर्तते तस्याः दृष्टौ त्रिपादी अर्थात् लोपशाकल्यस्य इति एषा त्रिपादी असिद्धा भवति। कुतः? यतः स्वरसन्धिः तत्र सपादसप्ताध्याय्यां वर्तते। ओमाङोश्च इति अपि च तत्र आदगुणः इति। अतः प्रकृते तृतीयं रूपं न लभ्यते। नाम गुणयुक्तं रूपम् अथवा पररूपयुक्तं रूपं न लभ्यते। तथा यदि केनापि क्रियते तर्हि तु सः प्रयोगः असाधुरेव इत्येव अस्माभिः तत्र प्रतिपादितम्। इति एतावान् विशेषः तत्र गतपाठे अस्माभिः चर्चितः। इदानीम् अग्रिमं विषयम् आदाय वयम् अग्रिमे विचारे प्रविष्टाः भवामः। एवञ्च अच्सन्धिप्रकरणस्यास्य एषः 29 अथवा 29 पाठः भवत्यारब्धः अस्तु। तत्र वयं साक्षात् व्याख्यातारमेव अनुसरामः। व्याख्याता किमस्ति कथयन् तत् पश्यामः।
भवतु। अन्तिमा पङ्क्तिः का पठिता आसीत् व्याख्यायाः, ताम् एकवारम् उक्त्वा अग्रे गच्छामि। अन्तिमा पङ्क्तिः गतपाठे इत्थं पठिता। वकारयकारयोः लोपस्य असिद्धत्वेन ताभ्यां व्यवहिततया अचपरकत्वाभावात् आशङ्कितः अत्सन्धिर्न भवति इत्यर्थः। तस्याः तु समन्वयनम् अस्माभिः कृतम्। इदानीम् अग्रे आयान्तु। किं कथयति? तदेवम् इक्सन्धिः एच् सन्धिश्च निरूपितः। नाम यणसन्धिः एतावता निरूपितः, किञ्च यान्तवान्तादेशसन्धिरपि निरूपितः। यणसन्धिः नाम इक्सन्धिः। यणसन्धेः नामान्तरम् इक्सन्धिः इत्यपि वक्तुं शक्यते। यतः इकः निमित्तीकृत्य तत्र कार्याणि भवन्ति, इकः आदाय तत्र कार्याणि भवन्ति। अथवा यणसन्धिः इति वक्तव्यं तर्हि यण इति आदेशमादाय तत्र कार्याणि भवन्ति। अतः इक्सन्धिरपि तस्य नाम भवितुम् अर्हति, यणसन्धिः इत्यपि नाम भवितुम् अर्हति। अवान्तरभेदाः एते सर्वेपि स्वरसन्धेः। स्वरसन्धिः इति नाम च कुतः, अथवा अच्सन्धिः इति च नाम कुतः? यतः अत्र अचामादाय एव प्राधान्येन कार्यं भवति इत्यर्थः। यणसन्धिः इति वदामश्चेदपि तर्हि यण आदेशसन्धिः इति अर्थः अवगम्यते। यणादेशसन्धिः इति कथयामः यदि, तर्हि यणादेशः केषां स्थाने इति चेत् स्वराणामेव स्थाने खलु, अर्थात् अचामेव खलु स्थाने। अतः अचः कथञ्चित् अचः अत्र कारणं भवन्त्येव सन्धिकार्ये इति कृत्वा अच्सन्धिः अपि अस्य नाम भवति। अपि च किम् अवान्तरभेदान्तरम् अत्र कथयति। किं तद्? एच् सन्धिः। एच् सन्धिः नाम तदेव यत्र यान्तादेशः भवति अथवा वान्तादेशः भवति। अतः यान्तवान्तादेशसन्धेः नामान्तरम् एच् सन्धिः इत्यपि वक्तुं शक्नुमः। कुतः? यतः प्रकृते स्वरेषु अपि विशेषेण ते एव स्वराः गृह्यन्ते ये एचि अन्तर्भवन्ति। अतः एचान् निमित्तीकृते एचोऽयवायावः इत्यतः आरभ्य लोपशाकल्यस्य इति सूत्रं यावत् या व्यवस्था पठिता सा व्यवस्था एच् सन्धौ अन्तर्भवति इति सः अपि सन्धिः अस्माभिः नाम एतावता ग्रन्थकारेण न्यरूपि अथवा निरूपितः इति। न्यरूपि इति प्रयोगः कर्मणि लुङि। अस्तु, ज्ञास्यते तदपि अग्रे, तस्य रूपं कथं भवति अथवा तद्गता व्यवस्था कथमिति ज्ञास्यते। अत्रत्यः विषयः न, एवमेव मुखादागतम्, अतः सः प्रयोगः उक्तः भवतु नाम। अग्रे तदुभयत्र अतिप्रसङ्गमाशङ्क्य समाधत्ते इति। तदुभयत्र नाम उभयत्र कुत्र? इकसन्धावपि अर्थात् यणसन्धावपि, अपि च एच् सन्धावपि अर्थात् यान्तवान्तादेशसन्धावपि। तत्र अतिप्रसङ्गमाशङ्क्य समाधत्ते नाम कस्यचित् अतिप्रसङ्गस्य आशङ्कां कृत्वा, अतिप्रसङ्गं नाम कस्यचित् अनपेक्षितस्य कार्यस्य तत्र प्रवृत्तिम् आशङ्क्य समाधत्ते नाम कश्चन प्रसङ्गः पूर्वं यः उक्तः पठितः वा अस्माभिः तस्य अत्र अतिव्याप्तिः अथवा अनपेक्षितप्रवृत्तिः या वर्तते ताम् आशङ्क्य पुनः आदौ शङ्काम् उपस्थापयति, तदनन्तरं समाधत्ते, तदनन्तरं समाधानं करोति इति। समाधत्ते किं कथं? तदर्थं वाक्यं पठनीयं। किं कथयति? कानि इत्यादिना। पश्यन्तु, नाम कानि इत्यतः आरभ्य वाक्ये इत्यर्थः। कानि सन्ति, कौ स्तः इत्यत्र अस्तेरल्लोपस्य अग्रे कथयिष्यति, व्याख्यायां प्रविशामः। कथयति यद्यपि तथापि इति अध्याहार्यम् इति। नाम कानि सन्ति इत्यतः पूर्वं यद्यपि इति योजनीयम् इत्यर्थः। यद्यपि कानि सन्ति कौ स्तः इत्यत्र अस्तेरल्लोपस्य स्थानिवद्भावेन यणादेशौ प्राप्तौ, तदनन्तरं तत्र तथापि इति योजनीयम् इत्यर्थः। तथापि न पदान्त इति सूत्रेण पदान्तविधौ तन्निषेधः न स्तः न भवतः इति। समीचीनं। तत्र पदान्तविधौ परनिमित्तः अजादेशः न भवति इति तत्र पठनवेलायां न पदान्त इति सूत्रे भवन्तः यदि
गत्वा तत्र पश्यन्ति व्याख्यायां मोतिलाल् बनारसीदास् टीका यदि अस्ति तर्हि न पदान्त इत्यस्य व्याख्यायां पृष्ठसङ्ख्या भवति 63 इति तत्र उक्तमासीत्। पश्यन्तु, पदान्तविधौ कानि सन्ति इत्युदाहरणम् अनुपदमेव मूले स्पष्टी भविष्यति इति तत्र उक्तमासीत् खलु। तस्य मूलम् इदानीम् उपस्थितं वर्तते अस्माकं पुरतः, अतः तद् अधुना अस्माभिः स्पष्टीक्रियमाणं वर्तते इत्यर्थः। अतः तत्र यद्यपि तथापि इति अध्याहार्यं, नाम वाक्यस्य अवगमनाय तत्र यद्यपि इति तथापि इति च योजनीयम् इति। तच्च क्व योजनीयमिति मया उक्तं, पुनरपि वदामि। यद्यपि इति आरम्भे एव योजयन्तु, नाम मनसि चिन्तयन्तु इति। वाक्यस्य अवगमनाय तत्र सौकर्यं भविष्यति इत्यर्थः। यद्यपि कानि सन्ति कौस्तः इत्यत्र अस्तेरल्लोपस्य स्थानिवद्भावेन यणावादेशौ प्राप्तौ तदनन्तरं तथापि इति योजयन्तु। तथापि नाम प्राप्तौ तथापि न भवतः, कुतः न भवतः तत्तु अग्रे पठिष्यते। यद्यपि पूर्वं पठितम् अत्र पुनः स्मरणं तस्य भविष्यति, अथवा पुनः पठनं तस्य भविष्यति इत्यर्थः। समीचीनम्। इदानीम् आयान्तु व्याख्यानं प्रति। कानि सन्ति कौस्तः इत्यत्र यद्यपि यणावादेशौ प्राप्तौ तथापि न भवतः इत्यन्वयः। नाम अभिप्रायः कः, नाम कानि सन्ति इत्यत्र यणादेशः प्राप्तः केन, इको यणचि इत्यनेन। कौस्तः इत्यत्र आवादेशः प्राप्तः केन, एचोयवायावः इत्यनेन। तथापि न भवतः, तथापि कुतः न भवतः तत्तु वक्ष्यते। एवं खलु कथयति। नन्वत्र नाम अत्र क्व अनयोः द्वयोः प्रयोगयोः इत्यर्थः। नन्वत्र इकारौकारयोः सकारपरकत्वात् अजपरकत्वाभावात् कथन्यणावोः प्राप्तिरित्यतः आहा। आदौ अस्यां पङ्क्तौ यः पूर्वपक्षः स्थापितः तम् अवगच्छन्तु। नन्वत्र अत्र नाम क्व, नाम एतदुदाहरणद्वये। किमुदाहरणद्वये? कानि सन्ति कौस्तः इत्यत्र। इकारौकारयोः नाम कानि इत्यत्र विद्यते यः इकारः अन्ते नकारात् परतः, औकारश्च तस्य कौस्तः इत्यत्र कौ इत्यत्र वर्तते औकारः अन्त्यः, यः च ककारात् परतः वर्तते। तयोः इकारौकारयोः सकारपरकत्वात् नाम आभ्यां परतः सकारः अस्ति भोः। कानि इत्यत्र इकारात् परतः सन्ति इत्यस्य सकारः वर्तते। कौस्तः इत्यत्र स्तः इत्यत्र औ इत्यस्मात् परतः सकारः वर्तते। एवं खलु। तदेव कथयति सकारपरकत्वात् अचपरकत्वाभावात्, नाम अचपरकत्वं नास्ति। एवं वा न वा? इको यणचि इत्यस्य कृते अचपरकत्वम् अपेक्षितम्, एचोयवायावः इत्यस्य कृतेपि अचपरकत्वम् अपेक्षितम्। उभयोः कृते अचपरकत्वस्य अपेक्षा अस्ति एव खलु, वा न वा? अतः कथयति अचपरकत्वाभावात् कथन्यणावोः प्राप्तिः, नाम यण च आव च यणावौ तयोः यणावोः नाम कानि सन्ति इत्यत्र इकारस्य यणादेशस्य नाम य इति आदेशस्य, कौस्तः इत्यत्र औकारस्य एचोयवायावः इत्यनेन औकारस्य प्राप्तिः कथम् इत्याशङ्क्यते। कुतः? यतः तदर्थं परतः अच् खलु अपेक्षितः। परतः अच् तु न दृश्यते खलु। परतस्तु अत्र सकारः दृश्यते। अस् धातोः सन्ति इति प्रथमाबहुवचने, पुनश्च स्तः इति प्रथमाद्विवचने प्रयोगः भवति। तत्र तु आरम्भे अकारः नास्ति एव, तत्र तु सकारः वर्तते। अतः कथन्यणावोः प्राप्तिः इत्यतः आह, अतः कथयति। आह नाम वदति अथवा कथयति। किमाह? अस्तेरल्लोपस्य स्थानिवद्भावेन इति मूले पश्यन्तु। नाम इत्यत्र क्व सन्ति स्तः इत्यत्र, अथवा कानि सन्ति कौस्तः इत्यत्र। अस्तेः अल्लोपस्य स्थानिवद्भावेन यणावादेशौ प्राप्तौ। समीचीनम्। अस् धातोः प्रथमा बहुवचने झि प्रत्ययः, झकारस्य अन्तादेशे अस् अन्त इ इति स्थितिः भवति। अस् अन्ति
असन्ति इति भवति। ततः परं तत्र श्नसोरल्लोपः इति सूत्रं, तेन सूत्रेण अत्र अस् इति धातोः यः अकारः वर्तते तस्य लोपः भवति प्रत्यये परतः, सार्वधातुके ङिति परतः। अत्र ङित् प्रत्ययः परतः वर्तते एव झि, तस्य ङित्वद् भावश्च सार्वधातुकमपि इत्यनेन क्रियते। सोऽपि विषयः कस्मिंश्चित् प्रसङ्गे अस्माभिः पूर्वं स्मृतः एव वर्तते। भवतु नाम श्नसोरल्लोपः इत्यनेन अत्र लोपः क्रियमाणः अस्ति इति तु एतावत्तु वयम् अवगन्तुं शक्नुमः पुनरपि। अतः असन्ति इत्यत्र असधातोः अकारस्य लोपः कृतः यदि, तर्हि किम् अवशिष्यते? सन्ति इति लभ्यते। समीचीनम्। एवमेव कौस्तः इत्यत्रापि खलु अस् धातुः एव भवति, द्विवचने तस् प्रत्ययः भवति, मेलनेन अस्तः इति जायते। अस्तः इत्यवस्थायां धातोः यः अकारः तस्य अ इत्यस्य श्नसोरल्लोपः इत्यनेन लोपः भवति। किं लभ्यते? स्तः इति लभ्यते। समीचीनम्। एवं किल। अतः अत्र लुप्तः यः अकारः सः स्थानिवद्भावं प्राप्नोति। कः आदेशः? लोपः इति आदेशः। कः आदेशः? लोपादेशः। स्थानिवद्भावं, स्थानिवत् स्यात् नाम अवत् स्यात्। अवत् यदि एषः लोपः जातः तर्हि तु अपरकत्वं लप्स्यते। लोपः अवत् जातः पुनः, तर्हि सः लुप्तः अपि अकारः यः वर्तते तस्य तद्धर्मातिदेशेन अथवा तद्धर्माध्यारोपेण, अध्यारोपः कस्मिन्? लोपे। तर्हि परतः अकारस्य नाम अकाररूपस्य अचः उपस्थितिः भविष्यति। अतः एव स्थानिवद्भावं प्राप्तं लोपादेशम् आश्रित्य नाम लोपादेशः यः वर्तते सः स्थानिवद्भावेन अधर्मं प्राप्तवान् इति कृत्वा तादृशम् इदानीं तर्हि लोपे अपि इदानीम् अचधर्मः प्रविष्टः। एवं खलु, लोपे अपि अचधर्मः प्रविष्टः इति कृत्वा इदानीम् अचपरकत्वम् अस्ति। अचपरकत्वम् अस्ति इति कृत्वैव तत्र कानि इत्यत्र इकारस्य यणादेशः, इको यणचि इत्यनेन यणादेशः स्यात्। यतः स्थानिवद्भावेन इदानीं परतः अ इति दृश्यमानः वर्तते। अतः एवमेव कौस्तः इत्यत्रापि स्थानिवद्भावेन लोपः यः अस्ति सः अवत् जातः इति कृत्वा अत्रापि अचपरकत्वे सति एचोयवायावः इत्यनेन आवादेशः स्यात्। एवं किल। तथा चेत् अनिष्टता भविष्यति, अन्यत् किमपि नास्ति। कान्य सन्ति काउस्तः, एवं किल इति अनिष्टाः प्रयोगाः लप्स्यन्ते इत्यर्थः। समीचीनम्। तस्य उपचारः उच्यमानः वर्तते। आदौ व्याख्याक्रमानुसारमेव गच्छामः। किं कथयति? असधातोः आदादिकाल् लटि नाम आदादिगणः भवति, तस्मात् लट् प्रत्ययः परतः भवति। नाम सर्वामपि रूपसिद्धिं कथयन् अस्ति। प्रथमपुरुषे सन्ति इति रूपं भवति। अस्तु, ज्ञातमेव अस्माभिः। किञ्च न पदान्तिति सूत्रपठनवेलायामपि ज्ञातमेव अस्ति। नाम पठितं विचारं वयं पुनः शृण्वन्तः स्मः इति कृत्वा अयं विचारः इतोपि दृढतया बुद्धौ स्थास्यति इति अहं विश्वसिमि। भवतु। कथयति? प्रथमपुरुषद्विवचने तु स्तः इति रूपम्, एवं खलु। अत्र स्तः इति रूपं भवति। उभयत्रापि श्नसोरल्लोपः इति धात्वादेकारस्य क्षन्तव्यं, धात्वादेः अकारस्य नाम धातोः आदिः यः वर्तते अकारः, तस्य धात्वादेः अकारस्य लोपः इति स्थितिः। लोपः भवति केन? श्नसोरल्लोपः इति। तत्र अल्लोपस्य स्थानिवद्भावेन अच्त्वात् नाम अल्लोपः अच्त्वं प्राप्नोति इति स्थानिवद्भावेन इत्यर्थः। अच्त्वेन अच्त्वात्
इकारौकारयोः नाम इकारस्य औकारस्य च अचपरकत्वात् नाम अचपरकत्वम् इदानीं स्थानिवद्भावेन लप्स्यते यणावादेशौ प्राप्नुतः इत्यर्थः नाम यणादेशः अवादेशश्च प्राप्नोति इति तस्य अर्थः इत्यर्थः। समीचीनम्। अतः तमाश्रित्य अत्र प्राप्नोति इति तस्य उपायस्तु अग्रे वक्ष्यते। अस्माभिः पूर्वं श्रुतमपि वर्तते। न पदान्त नाम पदान्तविधौ परनिमित्तम् अजादेशं परनिमित्तः अजादेशः न स्थानिवत् इति अस्माभिः पूर्वं पठितमेव वर्तते। समाधानं तदेव वक्ष्यते, परन्तु ततः पूर्वम् अन्यदपि किमपि वदति, तत् शृणुमः। अन्यद् यद् वदन्नस्ति तत् पठितः एव विषयः अस्ति पूर्वम्। अतः पूर्वं ध्यानेन श्रुतं चेत् अत्रत्यः विषयः झटित्येव अस्माकम् अवगतः भविष्यति। भवतु, किं कथयति? न च स्थानिवदादेशो नर्विधौ इति स्थानिवद्भावोऽत्र न सम्भवति। एवं खलु आदेशः स्थानिवत् स्यात् न तु स्थान्यदाश्रयविधौ इति पूर्वमुक्तं खलु। नाम आदेशः स्थानिवद् भवति, परन्तु अल्विधौ न, अनल्विधावेव इत्यर्थः पूर्वमस्माभिः ज्ञातः खलु। अतः स्थानिवदादेशो नल्विधौ इत्यनेन एव अत्र स्थानिवद्भावस्यापि निषेधः स्यात् इति न वक्तव्यम्। एवं खलु। कुतः न स्यात् तत्र कारणं पूर्वपक्षी कथयन्नस्ति इतोपि अग्रे। अल्लोपस्य स्थानीभूतः यः अकारः, आदेशः कः अत्र? लोपः। स्थानी कः? अकारः। अस् धातोः अकारः स्थानी। तं परं निमित्तत्वेन आश्रित्य अथवा परनिमित्तत्वेन आश्रित्य, तत्र परनिमित्तत्वेन इत्यपि पाठः दृश्यते। तम् अकारं परनिमित्तत्वेन आश्रित्य प्रवर्तमानयोः यणावादेशविध्योः, एवं खलु। नाम कानि इत्यत्र यणादेशः प्राप्यते, कौ इत्यत्र अवादेशविधिः प्राप्यते। अतः प्रवर्तमानयोः यणावादेशविध्योः स्थान्यराश्रयत्वादिति वाच्यम्। तत्र आदेशः स्थानिवत् स्यात् न तु स्थान्यराश्रयविधौ इति पूर्वं पठितं खलु। नाम स्थानीभूतः यः अल्, तम् अलम् आश्रित्य क्रियमाणः विधिः स्थानिवद्भावं न प्राप्नोति। नाम अल्विधौ स्थानिवद्भावो न भवति इति यत् पूर्वं पठितं। नाम स्थानिवदादेशो नल्विधौ इत्यत्र एव तत्र स्थानिवद्भावोऽपि उच्यते, किञ्च तस्य निषेधः अपि तत्रैव उच्यते। अतः अल्विधौ स्थानिवद्भावः न भवति इति तत्र उच्यते। नाम स्थानीभूतः यः अल्, तमाश्रित्य केवलं तमेव अलमाश्रित्य जायमानः यः विधिः सः स्थानिवद्भावं न प्राप्नोति इति तत्रैव खलु निषेधोऽपि उक्तः, अस्माभिः पठितं पूर्वम्। अतः स्थानिवदादेशो नल्विधौ इत्यत्र भोः अनल्विधौ इत्युक्तम् इति कृत्वा अत्र स्थानिवद्भावः एव न भवति इति न वक्तव्यं। कुतः न वक्तव्यम्? अग्रे कथयति। अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावोपपत्तेः। अस्तु, तेन यदि स्थानिवद्भावः अत्र न प्राप्यमाणः वर्तते तर्हि अपरमपि सूत्रं पठितं खलु अस्माभिः। अचः परस्मिन् पूर्वविधौ इति तेन वा अत्र स्थानिवद्भावः प्राप्यमाणः एव अस्ति खलु। कुतः? किं तेन उच्यते? अल्विध्यर्थमिदं। नाम अल्विधावपि स्थानिवद्भावः भवतु तदर्थम् इदम् इत्यर्थः। तत्र परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इत्युच्यते। अतः अचः परस्मिन् पूर्वविधौ इत्यस्य कृते यद्यदपेक्षितं तत्तत् सर्वमपि अत्र अस्ति एव। कथमस्ति तदग्रे कथयति। अल्लोपस्य क्ङिति परे, एवं खलु। नाम क्ङिति परतः क्ङित् प्रत्ययः परतः यदा भवति तदैव अत्र अल्लोपः सम्भवति। झि इति प्रत्ययस्य सन्ति इत्यत्र, तस् इति प्रत्ययस्य स्तः इत्यत्र ङित्वं वर्तते एव। तच्च कथं भवति इति उक्तमेव। सार्वधातुकमपि अपि सार्वधातुकं इदवत् स्यात्, तत्रापि ङित्वातिदेशः क्रियते। अतः अल्लोपस्य नाम परनिमित्तः अजादेशः प्रकृते यः अल्लोपः इत्याख्यः अचः स्थाने आदेशः वर्तते, नाम लोपादेशः वर्तते, सः परनिमित्तः वर्तते। नाम ङित् प्रत्ययं निमित्तीकृत्य सः प्रवृत्तः वर्तते। केन सूत्रेण? श्नसोरल्लोपः इत्यनेन।
अतः कथयति अल्लोपस्य किङिति परे विधीयमानस्य कस्य विधीयमानस्य अल्लोपस्य परनिमित्तक अजादेशतया नाम परनिमित्तः अजादेशः अस्ति एषः ङित् प्रत्ययं निमित्तीकृत्य प्रवर्तते एषः अपि च पूर्वत्वेन दृष्टस्य विधिः अपि अत्र प्राप्यमाणः वर्तते कथयति तत्स्थानीभूतात् अकारात् पूर्वत्वेन नाम लोपादेशः यः वर्तते तस्य स्थानीभूतः यः अकारः वर्तते तस्मात् पूर्वत्वेन कः अ इति यः वर्तते पूर्वत्वेन नैव स्थानीभूतः यः अ वर्तते तस्मात् पूर्वत्वेन दृष्टयोः नाम कयोः इकार औकारयोः सन्ति इत्यत्र पूर्वत्वेन कः वर्तते कानि इत्यत्र विद्यमानः इकारः स्तः इत्यत्र पूर्वत्वेन कः वर्तते कौ इत्यत्र विद्यमानः औकारः अतः दृष्टयोः इकार औकारयोः यणावादेशविधौ नाम तत्र यणादेशविधौ कर्तव्ये अथवा आवादेशविधौ कर्तव्ये इको यणचि इत्यनेन यणादेशविधौ कर्तव्ये एचोयवायावः इत्यनेन आवादेशविधौ कर्तव्ये अचः परस्मिन् पूर्वविधौ इति प्रवृत्तेरिति भावः समीचीनं किम् अभूत् यदि तत्र स्थानिवदादेशो नल्विधौ इत्यनेन स्थानिवद्भावः न प्राप्नोति परन्तु तत्र अचः परस्मिन् पूर्वविधौ इत्यनेन सूत्रेण तु स्थानिवद्भावः प्राप्नोत्येव खलु अतः तेन वा अत्र स्थानिवद्भावः भवितुम् अर्हत्येव किल अतः तेन अत्र स्थानिवद्भावः भवतु एवं वा न वा एवं खलु तर्हि ततः उच्यते तर्हि कुतः अत्र यणावादेशौ न भवतः इत्यतः आह भोः अचः परस्मिन् पूर्वविधौ इत्यनेन अत्र प्राप्तौ यणादेशः प्राप्तः कानि सन्ति इत्यत्र आवादेशः प्राप्तः कौ स्तः तर्हि कुतः न भवतः कर्तव्यौ खलु तौ अपि चेत् न कर्तव्यौ सर्वादौ तु कुतः न कर्तव्यौ चेत् अनिष्टः प्रयोगः लभ्यते वयं तु अनिष्टाचारिणः न इष्टाचारम् एव कुर्मः अस्माभिः शिष्टैः यः पन्थाः आश्रितः तमेव पन्थानम् अनुसरामः अतः सः शब्दविषयकः पन्थाः भवतु नाम अथवा वेदधर्मस्य पन्थाः भवतु नाम अथवा जीवनस्य यः कोऽपि पन्थाः भवतु नाम अतः शिष्टान् अतिक्राम्य वयं न अग्रे गच्छामः अतः प्रकृते अपि एतादृशी अव्यवस्था जायमाना वर्तते अतः शिष्टेन एव वयं रक्षिताः स्मः अस्याः अव्यवस्थायाः तत्र निषेधस्य विधानद्वारा अतः निषेधोपचारः अत्र क्रियते स च कः इत्यतः आह किमाह न पदान्तेति सूत्रेण पदान्तविधौ तन्निषेधादिति मूले पश्यन्तु तथापि यद्यपि तथापि इति अध्याहार्यं खलु अतः मूले यणावादेशौ प्राप्तौ नाम यद्यपि यणावादेशौ प्राप्तौ तथापि यद्यपि क्व अध्याहार्यं कानि सन्ति इत्यतः पूर्वं कानि सन्ति कौ स्तः इत्यत्र अस्तेरल्लोपस्य एतदनन्तरमपि यद्यपि योजयितुं शक्नुमः यद्यपि स्थानिवद्भावेन यणावादेशौ प्राप्तौ अथवा यद्यपि आरम्भे अपि योजयितुं शक्नुमः क्षतिर्नास्ति वाक्यस्य आकाङ्क्षा न नङ्क्ष्यति योग्यता न नङ्क्ष्यति सामर्थ्यं भविष्यत्येव अतः यद्यपि कानि सन्ति कौ स्तः इत्यत्र अस्तेरल्लोपस्य स्थानिवद्भावेन यणावादेशौ प्राप्तौ तथापि न पदान्त इति सूत्रेण पदान्तविधौ तन्निषेधान् न स्तः इति पदान्तविधौ तन्निषेधात् नाम किन्निषेधः स्थानिवद्भावस्य निषेधान्न भवतः इत्यर्थः उक्तमेव खलु न पदान्तद्विरवचनवरे अलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु कः अभिप्रायः सूत्रार्थः कः पदान्तस्य चरमावयवे द्विर्वचनादौ च कर्तव्ये परनिमित्तः जादेशः न स्थानिवत् इति पठितं भवतु व्याख्यातारमनुसरन्तु पदान्तभूत इकार औकारयोः स्थाने एवं खलु पदान्तभूतेकारौकारयोः स्थाने भवतोः नाम जायमानयोः इत्यर्थः भवतोः यणावादेशयोः
पदचरमावयवतया नाम कानि इत्यस्य चरमावयवत्वेन अत्र इकारः वर्तते। तयोः कर्तव्ययोः तयोः स्थाने च यः आदेशः कर्तव्यः कः यणादेशो वा अथवा अवादेशो वा पदस्य चरमावयवभूतौ यौ इकार औकारौ वर्तेते तयोः तदेव यणावादेशयोः कर्तव्ययोः इत्यत्र अन्वयः यणावादेशयोः पदचरमावयवतया तयोः कर्तव्ययोः परनिमित्तकस्य अयादेशस्य अल्लोपस्य स्थानिवत्वनिषेधादित्यर्थः। नाम प्रकृते स्थानिवद्भावः एव न भवति भोः निषेधः उक्तः वर्तते। तत्र दशविधयः ये परिगणिताः न पदान्तीति सूत्रे ये च अस्माभिः पूर्वं विस्तरेण पठिताः। तत्र पदान्तविधौ कर्तव्ये अपि पदान्तचरमावयवविधौ कर्तव्ये अपि तत्र परनिमित्तः अजादेशः स्थानिवद्भावं न प्राप्नोति। भवतु नाम तत्र किं तद् अचः परस्मिन् पूर्वविधौ इत्यनेन प्राप्यमाणः सः स्थानिवद्भावः लोपादेशे तथापि न भवति। कुतः? यतः अचः परस्मिन् पूर्वविधौ इत्यस्यापि निषेधः अस्माभिः पूर्वं पठितः न पदान्तद्विर्वचन इत्यादि सूत्रम्। समीचीनम् इति कश्चन विशेषः अत्र उक्तः। यद्यपि तदेव यत् पूर्वं पठितं सन्धिद्वयं तत्सन्धिसम्बद्धम् एव अत्र एतं विचारम् उपस्थापितवान् ग्रन्थकारः इत्यर्थः। अत्र सम्बन्धः एचोयवायामः इत्यस्यापि वर्तते इको इणचि इत्यस्यापि वर्तते। अतः सम्बन्धः किञ्च पूर्वं पठितां व्यवस्थाम् अपि दृढीकारयन् प्रकृते स्थानिवद्भावव्यवस्थामपि समग्रां स्मारितवान्। पश्यन्तु, स्थानिवदादेशो नल्विधौ इत्यतः आरभ्य अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचन इत्येतावत्पर्यन्तां समग्रामपि व्यवस्थां स्मारितवान् ग्रन्थकारः। इतः अग्रे तु तत्र भिन्नः सन्धिः पठिष्यते। परन्तु नाम पदान्तविधौ अन्यानि उदाहरणानि अस्माभिः पूर्वं पठितानि। यद्यपि तत्रैव पूर्णतया अवगन्तुं यत्नः कृतः, तथापि स्मृतिपटलात् कदाचित् यदि सः विषयः विस्मृतः स्यात् तर्हि अग्रे उपस्थिते सति निश्चयेन सोऽपि विषयः दार्ढ्यं प्राप्स्यति। किञ्च स्थानिवद्भावविचारः एषः अपि असकृत् शास्त्रे अग्रे आयास्यति। सम्यक्तया पूर्णतया अयं विचारः अस्माकं बुद्धौ सुदृढतया स्थितः उपविष्टश्च भविष्यति इत्यत्र नास्ति संशयः। भवतु नाम इति एतावान् विचारः कश्चन अत्र उपास्थापि ग्रन्थकारेण इतः परं व्याख्यागत अवतरणिकां पठन्तः ग्रन्थस्य अग्रिमं प्रतिपाद्यं विषयं प्रविशामः। किं कथयति? अथ एकादेशसन्धिं निरूपयितुमाह। इतः परम् अत्सन्धावेव एकादेशसन्धिविषयः उच्यते। एकश्चासौ आदेशश्च एकादेशः। द्वयोः स्थाने कश्चन एकादेशः अत्र भवति, एक एव आदेशः भवति इति अर्थः। अथ इति शब्दः आरम्भार्थे अथवा मङ्गलादिषु अर्थेषु अनेकस्मिन् अर्थे प्रयुज्यते। अत्र अग्रे कथयिष्यमाणस्य विषयस्य आरम्भद्योतकम् अव्ययम् अथ इति भवतु। तत्रादौ तु अधिकारं कथयति। तत्र किं कथयति? एकः पूर्वपरयोः इति। समीचीनम्। षष्ठाध्यायः भवति। प्रथमः तत्र पादः भवति। चतुरशीतितमं च सूत्रं भवति। समीचीनम्।
तत्र सूत्रक्रमः इत्थं भवति। यः अस्माभिः सूत्रक्रमः अष्टाध्यायी अस्माकं पुरतः स्यादेव। वान्तो इ पुनः इको एणचि इत्यतः इको एणचि एचो यव यावः वान्तो इ प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यो शक्यार्थे क्रय्यस्तदर्थे क्षय्यजय्यो शक्यार्थे क्रय्यस्तदर्थे इत्यत्र यथा यान्तादेश निपातनं कृतं तद्वद् वेदे अपि भवति। अतः ततः अग्रे एकं सूत्रम् इतोपि वर्तते। भय्यप्रवय्येत् छन्दसि तच्च सूत्रं वैदिकप्रक्रियायां प्रायः पठिष्यति। तदनन्तरम् अस्ति अयम् अधिकारः कः एकः पूर्वपरयोः इति। आम्, पदपरिचयः एकः इति एक इति संख्यावाचकशब्दस्य एक इत्यस्य संख्यावाचकशब्दस्य पुल्लिङ्गे प्रथमाविभक्तेः एकवचने भवति एकः। प्रथमाविभक्तेः एकवचनम् अत्र भवति। नित्य एकवचनान्तः शब्दः अयं संख्यावाचकः। पूर्वपरयोः पूर्वञ्च परञ्च पूर्वपरे तयोः पूर्वपरयोः अथवा पूर्वश्च परश्च इति वा वक्तुं शक्यते। पूर्वपरौ तयोः पूर्वपरयोः इतरेतरयोगद्वन्द्वसमासो भवति। स च समासः समासप्रकरणे ज्ञास्यते इत्युक्तमेव। संहितायाम् इत्यनुवर्तते। संहितायाम् इत्यस्य प्रकृते अनुवर्तनम् अस्ति। अर्थः अस्य सूत्रस्य अस्ति ज्ञातव्यः। कथयति तावदेव। किं कथयति इत्यधिकृत्य तावदेव। नाम एषः अधिकारः वर्तते। स्वदेशे फलशून्यत्वम् उत्तरोत्तरं फलजनकत्वम् अधिकारलक्षणम् इत्यस्माभिः पठितमेव। समीचीनम्। तत्र व्याख्याता किं कथयति तत् पश्यन्तु। पदद्वयात्मकम् इदं सूत्रम् उत्तरत्र अनुवृत्त्यर्थं पठित्वा कतिपयसन्धयो विधास्यन्त इत्यर्थः। नाम अत्र उत्तरत्र अनुवृत्त्यर्थं नाम पदद्वयात्मकमिति सूत्रम् अत्र उत्तरत्र नाम इतः अग्रे अस्य अनुवर्तनं गच्छतु। अधिकारसूत्रमिदं पठित्वा नाम अत्र पठित्वा कतिपयसन्धयः विधास्यन्ते इति तत्र मूले यदुक्तं तस्य मूले उक्तस्य सूत्रार्थस्य अर्थपूर्णम् इदम् अधिकृत्य नाम किं? यदि अहं वदामि गत्वा आगच्छामि अथवा भुक्त्वा उपविशामि इति खलु, तर्हि अत्रापि त्वा प्रत्ययः अस्ति एव खलु, तस्य स्थाने ल्यप् जातः वर्तते। अधिकृत्य इति अधिकृत्य एवं खलु। इति अधिकृत्य किम् इति अधिकृत्य किं तद् व्याख्याता स्पष्टीकुर्वन् अस्ति। पश्यन्तु। इति अधिकृत्य नाम एतत् एकः पूर्वपरयोः इति पदद्वयात्मकं यत् सूत्रं वर्तते तत् सूत्रम् अधिकृत्य नाम एतत् सूत्रम् उत्तरत्र अनुवृत्त्यर्थं पठित्वा इति कस्य अर्थः? अधिकृत्य इत्यस्य अर्थः। नाम अग्रिमविद्यमानेषु सूत्रेषु तत्र अनुवृत्त्यर्थं पठित्वा कतिपयसन्धयः विधास्यन्त इति नाम विधास्यन्त इत्यर्थः इत्यत्रापि पश्यन्तु। अधुनैव अस्माभिः सूत्रं पठितं तत्र गतपाठे पठितमासीत् किल, श्लोपशाकल्यस्य कथमस्ति? विधास्यन्ते इत्यर्थः अयादेशः, विधास्यन्तय इत्यर्थः, तदनन्तरं लोपशाकल्यस्य इत्यनेन यकारलोपः, विधास्यन्त इत्यर्थः। नाम केचन सन्धयः अग्रे विधास्यन्ते इति तत्र एवं रीत्या अध्याहृत्य तत्र अधिकृत्य इति उक्तस्य वाक्यस्य सङ्गतिः कर्तव्या इत्यर्थः। अथवा अधिकृत्य आदगुणः इत्यादीनि सूत्राणि अग्रे आरभ्यन्ते इति वा तत्र अस्माभिः वाक्यसमन्वयनं कर्तव्यम् इत्यर्थः। समीचीनम्। अस्तु। क्व यावत् अस्य अधिकारः इति चर्चा तु नानेन कृता न च मूले अपि कृता वर्तते, परन्तु स्पष्टतया अस्माकं तत्र अवधारणा भवतु इति कृत्वा आदौ एव उच्यते। तत्र
इतः आरभ्य नाम एकः पूर्वपरयोः इत्यतः आरभ्य 81तमम् इदं सूत्रं भवति। अस्मिन्नेव पादे तत्र नैव 81 न 84तमं सूत्रं भवति एतत् एकः पूर्वपरयोः इति इत्यतः आरभ्य अग्रे सूत्रमागच्छति ऋत् उत् इति 90तमं सूत्रं भवति। ऋत् उत् भवतां पुरतः अष्टाध्यायी अस्ति यदि भवन्तः द्रष्टुं शक्नुवन्ति। 61109 एतावत् पर्यन्तं ऋत् उत् इति सूत्रं यावत् एकः पूर्वपरयोः इति सूत्रस्य अधिकारः भवति इत्यर्थः। नाम तत्र यावत् अस्य अधिकारः गच्छति। कुतः तत्र यावदेव गच्छति इति चेत् व्याख्यानात् तद् ज्ञास्यते अग्रे अग्रे। समीचीनम् इति एतदनन्तरम् अष्टाध्याय्यां तु सूत्रं किं वर्तते अन्तादिवच्च। तदनन्तरं किं वर्तते षत्वतुकोरसिद्धः। ततः परं वर्तते यत् सूत्रं तद् अत्र पठ्यमानः वर्तते ग्रन्थकारेण। किं तत् सूत्रम् आद्गुणः इति। समीचीनं पदपरिचयः। एकः पूर्वपरयोः इत्यस्य तु अर्थः ज्ञातः खलु। नाम पूर्वं विद्यमानः यः वर्तते परतः च विद्यमानः यः वर्तते तयोः उभयोः स्थाने कश्चन एकः भवति। पूर्वपरयोः इत्यत्र षष्ठी वर्तते। षष्ठीविभक्तेः द्विवचनान्तं तद् वर्तते। नाम पूर्वः यः वर्तते परश्च यः वर्तते तयोः उभयोः स्थाने कश्चन एकः वर्तते। कः तयोः उभयोः स्थाने कः सः एकः भवति इति तु उत्तरत्र पठिष्यमाणैः सूत्रैः तद् वक्ष्यते। एवं किल। तत्तु अग्रे यानि सूत्राणि अस्माभिः पठिष्यन्ते तैः सूत्रैस्तदुच्य तद्वक्ष्यते। एवं खलु। अतः प्रकृते पूर्वपरयोः एकः कश्चन आदेशः भवति इत्यर्थः। समीचीनं। तर्हि आद्गुणः इति सूत्रम् आरब्धं। तत्र आत् इति पञ्चमी। झलाञ्जषोन्ते इति सूत्रम् अग्रे पठिष्यते। तेन जष्ट्वेन तत्र दकारः श्रूयमाणः वर्तते। आद् वस्तुतः आत् इति तपरकरणं तत्र वर्तते। नैव क्षन्तव्यः तपरकरणं नास्ति परन्तु पञ्चमीविभक्तेः एकवचनम् अस्ति। तद् दोषेण निर्गतं मुखात्। कथयति तदेव खलु कथयति अग्रे आदिति पञ्चमी न तु तपरकरणम्। अत्र सामान्येन भ्रमः जायते सर्वेषां। यद्यपि मम भ्रमः नास्ति दोषवशादेव मुखात् अवगतं परन्तु दोषः अपि भ्रमजन्यः एव इति कृत्वा दोषः अङ्गीक्रियते। अस्तु। तर्हि आदिति पञ्चमी कस्य शब्दस्य इत्यस्य शब्दस्य यथा राम इति अकारान्तस्य पञ्चमीविभक्तेः एकवचने रामात् इति भवति। तद्वत् इत्यस्यापि अकारान्तस्य पञ्चमीविभक्तेः एकवचने आत् इति भवति इत्यर्थः। न तु तपरकरणं। नाम इदम् अत्र तपरकरणं नास्ति। कुतः व्याख्यानात् इति कथयति अग्रे। एकः पूर्वपरयोः इत्यधिकृतम्। एकः पूर्वपरयोः इत्यस्य अधिकारः प्रकृते वर्तते। तदाह किञ्च संहितायाम् इत्यपि अधिकारः अस्ति एव खलु। सत्यम्। अपि च तदाह किमाह नाम सूत्रार्थमाह। परन्तु अत्र अचि इत्यपि अनुवृत्तिः वक्तव्या खलु। अवर्णात् अचिपरे व्याख्यात्र एतावता तु नोक्ता सा अनुवृत्तिः। अतः तत्र इको यणचि इति यत् सूत्रम् अस्माभिः पूर्वं पठितं तस्मात् सूत्रात् अत्र अचि इत्यस्यापि अनुवर्तनं स्वीकर्तव्यम्। एवं किल। एकः पूर्वपरयोः इति तु अस्ति एव अचि संहितायाम् इति। अतः तद्वक्तुम् अयं प्रायः विस्मृतवान् वा अग्रे वक्ष्यति वा न ज्ञायते। अस्तु बहु नाम। तदाह किमाह अवर्णात् अचीत्यादिना मूले पश्यन्तु। अवर्णात् अयमर्थः कुतः लब्धः आत् इत्यस्मात्। अचिपरे अयमर्थः कुतः लब्धः इको यणचित्यतः अचीतीयः यत्पदम् आगतं तत्र च तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थित्या लब्धः। कः अर्थः अचिपरे। पूर्वपरयोः एकः इति अर्थः कुतः लब्धः सद्यः एव यः अधिकारः पठितः एकः पूर्वपरयोः इति। गुण आदेशः नाम गुण इति आदेशः स च एकादेशः।
सः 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 गुणः कः? सः एकः नाम कश्चन एक आदेशः भवति, सः गुणाख्यः उक्तमेव खलु। एकः नाम तत्र अवर्णादचि परे पूर्वपरयोः एकः गुण आदेशः नाम कश्चन एकः भवति, सः कः? सः गुणः भवति। आदेशः स्यात् संहितायां, नाम संहिता इति अनुवर्तते एव इत्यर्थः। समीचीनं। रूपमुच्यते किम्? उपेन्द्र इति। उपेन्द्रः कथयति उप इन्द्र इति स्थिते पकारात् अकारस्य, एवं खलु, तस्मात् इकारस्य च, एवं खलु। नाम उप इत्यत्र पकारात् परतः कः वर्तते? अकारः वर्तते, सः अत्र पूर्वत्वेन ग्राह्यः। समीचीनं। तस्मात् इकारस्य, तस्मात् परतः कः? इकारः वर्तते, इन्द्र इत्यस्य इकारस्य च पूर्वपरयोः। इदानीम् अत्र इदमपि स्पष्टीकर्तव्यं, पूर्वत्वेन अत्र पकारोत्तरवर्ती अकारः एव कुतः गृह्यते? उप इत्यस्य उकारं वयम् आद्यं गृहीतुं न शक्नुमः वा? इति चेत् शक्नुमः, परन्तु तस्मात् परतः अच् अपि अपेक्षितः। या च सूत्रस्य अपेक्षा वर्तते। किं तस्मात् परतः अच् अस्ति वा? इति चेत् नास्ति। तस्मात् परतः कः अस्ति? पकारः अस्ति। अतः किं वयम् आद्यम् अत्र उकारं स्वीकर्तुं शक्नुमः वा? इति चेत् सूत्रान् न स्वीकर्तुं शक्नुमः। अतः विग्रहवेलायां तत्र उप इन्द्र इत्यवस्थायां यस्मात् अचः परतः, यस्मात् अकारात् परतः, क्षन्तव्यः, उकारस्तु सूत्रां न स्वीकर्तुं शक्यते, यतः सः तु अकारः एव नास्ति, अतः तत्र तु विप्रतिपत्तिरेव नास्ति। अन्त्ये कदाचित् शङ्का स्यात्, द्र इत्यत्र उपेन्द्र द्र तत्र अकारः अस्ति, सः अत्र अवर्णरूपेण स्वीकर्तुं शक्यते वा? इति चेत् न स्वीकर्तुं शक्यते। कुतः? यतः तस्मात् परतः अच् अपेक्षितः, एवं वा न वा? अतः तत्र उप इन्द्रः इत्यवस्थायां पकारोत्तरवर्ती यः अकारः वर्तते, सः अकारः एव अत्र पूर्वत्वेन ग्राह्यः। समीचीनं। परत्वेन तु इन्द्र इत्यस्य इकारः यः वर्तते अचरूपः, स एव गृह्यते इत्यर्थः। समीचीनम्। अतः कथयति उपेन्द्र इति स्थिते पकारात् अकारस्य तस्मात् इकारस्य च पूर्वपरयोः, नाम पूर्वः अकारः परः इकारः, तयोः कण्ठतालुस्थानकयोः, नाम कण्ठस्थानी कः वर्तते? अकारः। तालुस्थानवान् कः वर्तते? इकारः। पूर्वं विद्यमानः तत्र अकारस्थानवान्, परतः विद्यमानः इकारः तालुस्थानवान् इति कृत्वा तयोः तथाविधः एकः गुणः एकारः भवति। नाम तथाविधः एव कश्चन एकः गुण इति आदेशः, सः कः? एकारः भवति, ए इत्याख्यः आदेशो भवति इत्यर्थः। एवं खलु। अतः उप इन्द्र इत्यवस्थायां कुतः कथयति अग्रे? आन्तरतम्यात्, नाम अनयोः इदानीं नाम उभयोः उच्चारणस्थानपरिगणनम्, इदानीं उच्चारणस्थानपरिगणनेन उच्चारणस्थानद्वयं लब्धं वर्तते। किम्? अकारः कण्ठस्थानवान्, अपि च एकारः तालुस्थानवान्। अतः गुणवर्णेषु तादृशः एव येषां स्थाने आगन्तुं शक्नोति यस्य उच्चारणस्थानं तत्र कण्ठः अपि वर्तते, तालु अपि वर्तते, स च त्रिषु गुणवर्णेषु अ ए ओ इत्येतेषु एकारः एव। अतः अत्र अनयोः उभयोः स्थाने यः एकः आदेशरूपेण वर्णः आगत्य तिष्ठति, सः वर्तते ए इति। अतः तत्र उप इ अनयोः स्थाने, नाम अ इ अनयोः स्थाने ए इति आगत्य तिष्ठति। अतः उप् ए नन्द्रः मेलनेन उपेन्द्रः इति प्रयोगः भवति इत्यर्थः। समीचीनम्। अस्तु। ततः परम् उदाहरणमत्र वर्तते गङ्गोदकम् इति। इदानीम् ओ इति गुणवर्णस्य एकादेशरूपेण उदाहरणं प्रस्तौति। गङ्गा उदकम् इति स्थिते, गङ्गायाः उदकं गङ्गा उदकम् इति। अस्तु। गङ्गा उदकम् इति स्थिते
आकारस्य उकारस्य च नाम गङ्गा इत्यत्र विद्यमानः वर्तते पूर्ववर्णः आकारः, उदकम् इत्यत्र विद्यमानः वर्तते पूर्ववर्णः उकारः। अतः कथयति आकारस्य उकारस्य च कण्ठोष्ठस्थानकयोः नाम तत्र अकारः कण्ठस्थानकः वर्तते, ओकारः ओष्ठस्थानकः वर्तते। अतः उभौ एतौ कण्ठोष्ठस्थानकौ वर्तते। अतः अनयोः कण्ठोष्ठस्थानकयोः तथाविधः एकः गुणः ओकारः नाम तथाविधः एव कश्चन एकः गुण आदेशः भवति, सः ओकारः भवति। कुतः? यतः ओकारे तत्र कण्ठधर्मः अपि वर्तते, अपि च ओष्ठधर्मः अपि वर्तते। नाम कण्ठस्थानधर्मः अपि वर्तते अथवा अपि च ओष्ठस्थानधर्मः अपि वर्तते। अतः अनयोः द्वयोः अपि उभयोः स्थाने ओ इत्येव भवति इति। अतः अत्र गङ्गा उदकम् इति मेलनेन गङ्गोदकम् इति रूपं भवति। नाम आ उ अनयोः स्थाने ओ इति भवति, गङ्ग् ओ दकं मेलनेन गङ्गोदकम् इति प्रयोगो भवति इत्यर्थः। समीचीनम् इति द्वितीयम् उदाहरणं प्रस्तुतं। परन्तु एकम् उदाहरणमहं त्यक्तवान् वा इति। अस्तु, तद् अधुना पश्यामः। ओहो, अहं तु किञ्चित् दीर्घमेव जम्प् कृत्वा अग्रे आगतवान्, एकां पङ्क्तिं त्यक्तवान् एव अहम्। अथ प्रत्याहारेषु एषा पङ्क्तिः। अस्तु, चिन्ता नास्ति, भवन्तः क्षाम्यन्तु। अतः गतपङ्क्तिं गच्छामः, अवगमिष्यन्ति एव च भवन्तः, क्लेशो नास्ति। किमुक्तम्? अथ प्रत्याहारेषु स्ववाच्यवाच्येषु उक्तान् लक्षणान् स्मारयितुं दीर्घविषयोदाहरणमाह रमेशः इति। नाम तत्र अस्माभिः पूर्वं तत्र नाझ्झरु इति सूत्रपठनवेलायां सर्वान्ते नाम तत्र सति ग्रहणकशास्त्रे अपि अत्र विद्यमानाः नाम तत्र अणुदित्सवर्णस्य चाप्रत्ययः इति सूत्रं यदा अस्माभिः तत्र विचार्यमाणम् आसीत्, नाझ्झरु इति सूत्रम् आदाय च तत्र विचारः यदा संज्ञाप्रकरणे क्रियमाणः आसीत्, तत्र सिद्धान्तः कश्चन पठितः। नाम प्रत्याहारवर्णाः ये भवन्ति ते वर्णाः स्ववाच्यवाच्यानां अपि तत्र ग्रहणं कुर्वन्ति। प्रत्याहारस्थाः ये प्रत्याहाराः ये वर्तन्ते अच् अक् अण् इत्यादयः, तेषां वाच्याः के? तेषां वाच्याः तद्गतवर्णाः। तेषामपि वाच्याः के? तेषामपि वाच्याः भवन्ति दीर्घप्लुतादयः भेदाः। अतः तेषु उक्तां लक्षणां स्मारयितुं नाम तत्र लक्षणया अस्माभिः तत्र विद्यमानेन अकारेण इकारेण वा तेषां दीर्घाः भेदाः अपि गृहीताः सन्ति। तत्र च कारणं तत्र अस्माभिः पूर्वं पठितमेव। नाम अणुदित्सवर्णस्य चाप्रत्ययः इति सूत्रेण स अभिधीयमानः अण् तत्र सवर्णस्य ग्राहकः भवति, तत्र लक्षणकारणं भवति, लक्षणवशादेव सः गृहीतुं शक्नोति इति कश्चन सिद्धान्तः पूर्वम् अस्माभिः पठितः। सः सद्यः यदि उद्ग्रन्थस्थः पठितः सिद्धान्तः सद्यः यदि स्पष्टः नास्ति तर्हि अणुदितसवर्णस्य चाप्रत्ययः इत्यनेन प्रत्याहारेषु विद्यमानैः स्वरैः ह्रस्वरूपेण दृश्यमानाः ये स्वराः सन्ति तैः स्वरैः दीर्घादयः अपि स्वराः गृहीताः भवन्ति इति एतां पठितां व्यवस्थां स्मारयितुं दीर्घविषयोदाहरणमाह नाम दीर्घविषयस्य उदाहरणमत्र कथयति। किं तद्? रमेशः इति। रमायाः ईशः रमेशः, रमा ईश इति स्थिते। आकारस्य ईकारस्य च स्थाने पूर्ववत् एकः गुणः एकारः। नाम अत्र सूत्रे तु आत् इत्युक्तं, तत्र आत् इति पञ्चमी विभक्तेः नाम तत्र आत् इति अ इति ह्रस्व अकारस्य पञ्चमी विभक्तेः एकवचनम् उक्तं। तर्हि तेन दीर्घः गृहीतुं न शक्यते इति न। कुतः? पूर्वं पठितमस्ति अस्माभिः अणुदित्सवर्णस्य चाप्रत्ययः इति बलात् अत्र विद्यमानेन ह्रस्व अकारेण दीर्घस्यापि आकारस्य ग्रहणं भवति इति कृत्वा अत्र आकारः गृहीतः भवति। नाम आकारः अपि अत्र आत् इत्यनेन गृहीतः भवति। अतः अस्मात् रमा इत्यस्मिन् शब्दे विद्यमानात् आकारात् परतः यदा
अच् भवति, ई रूपः अच् यदा भवति तदा पूर्वपरयोः स्थाने गुण एकादेशः अत्र भवत्येव। स च पूर्ववत् एकारः एव स्थानसाम्यात् आन्तरतम्यात् लभ्यते इत्यर्थः। समीचीनम्। अतः रमेशः इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। ततः परं गङ्गोदकम् इति मया पूर्वं व्याख्यातमेव। गङ्गा उदकम् इति स्थिते आकारस्य उकारस्य च कण्ठोष्ठस्थानकयोः तथाविधः एकः गुणः ओकारः इत्यर्थः। समीचीनम्। अतः एतद् उदाहरणत्रयम् अत्र मूले प्रदत्तं। किं तत्र उपेन्द्रः, रमेशः, गङ्गोदकम् इति च। एवञ्च गुणवर्णेषु अस्माभिः द्वयोः गुणवर्णयोः उदाहरणं दृष्टं। नाम गुणवर्णः कति? त्रयः। के च ते? अ, ए, ओ। तत्र ए इत्यस्य उदाहरणम् उपेन्द्रः, रमेशः इति उदाहरणद्वयं दृष्टम्। ओ इति गुणवर्णस्य उदाहरणम् एकादेशत्वेन तत्र गङ्गा उदकम् इत्यनयोः स्थाने एकादेशः यः जातः सः ओकारः, तस्य उदाहरणमपि अस्माभिः अत्र इदं स्फुटीकृतं गङ्गोदकम् इति। समीचीनम्। अवशिष्टः गुणवर्णेषु एकः कः? अ इति। तस्य उदाहरणम् इदानीम् अस्माभिः अग्रे द्रष्टव्यं वर्तते। उदाहरणद्वयं तस्य अग्रे साधयिष्यते। कृष्णर्धिः अपि च तवल्कारः इति। तयोः द्वयोः उदाहरणयोः सिद्ध्यर्थम् अस्ति कश्चन विशेषस्तत्र। स च विशेषः तद्विशेषाय अग्रे परिभाषा अपि वक्ष्यते। उरण्रपरः इति काचित् परिभाषा अथवा कश्चन विशिष्टनियमः अस्माभिः पठिष्यते। ततः पूर्वं नाम अग्रिमसूत्रप्रवेशात् पूर्वम् अग्रिमसूत्रस्य अपेक्षा अथवा अग्रिमसूत्रस्य कृते प्रस्तावना अथवा अग्रिमसूत्रस्य कृते तत्र अवतरणिका काचित् अत्र उच्यमाना वर्तते। सा च अवतरणिका अस्माभिः सम्यक् बुद्धौ स्थापनीया। ततः परं सूत्रस्य अवगमने अथवा अग्रिमायाः व्यवस्थायाः अवगमने तु तत्र अधिकः कालः अपेक्षितः इति नास्ति। अस्तु, किं कथयति तत् पश्यामः। कृष्णर्धिः इत्यत्र कृष्णऋद्धि इति स्थिते मम पुस्तकस्य पाठे अत्र कृष्णार्धि इति जातं वर्तते। तत् किञ्चित् परिष्करणीयमिति भाति। णकारात् परतः तत्र आकारः अपि योजितः अभूत् वा इति मम भाति। अतः तत्र एकः आकारस्य मात्रा अपसारणीया इति मे भाति। यतः कृष्णार्धिः इति नास्ति, अनिष्टः प्रयोगः। प्रयोगस्तु कः? कृष्णर्धिः इत्येव ण एव तत्र श्रूयेत। भवतां पुस्तकेषु यदि अत्र व्याख्यायां कृष्णर्धिः नाम ह्रस्व अकारयुक्तः एव ण इति वर्णः वर्तते तर्हि चिन्ता नास्ति, क्लेशो नास्ति। परन्तु मम पुस्तके तत्र कृष्णार्धि इति अस्ति। तत्तु अशुद्धम्। अतः तत्र आकारस्य अतिरिक्ता मात्रा या युक्ता अभूत् सा टङ्कणदोषवशादेव इत्येव तत्र अवगच्छन्तु। अस्तु, किं कथयति? कृष्णर्धिः इत्यत्र कृष्णर्धिः इति स्थिते का स्थितिः भवति? कृष्णऋद्धिः, कृष्णस्य ऋद्धिः, कृष्णऋद्धिः इति स्थिते आदुगुणः इति प्राप्तम्। कुतः प्राप्तम् आदुगुणः इति किं कथयति? अवर्णात् अचिपरे पूर्वपरयोः स्थाने गुण एकादेशः स्यात्। अत्र कृष्ण इत्यत्र अवर्णः अस्ति एव ण इत्यत्र। ततः परतः अच् अपि अस्ति एव। अतः आदुगुणः इति सूत्रम् अत्र प्राप्तं भवति। कथयति अत्र ययोः द्वयोः स्थाने, नाम अहं कथयन् अस्मि सद्यः तु, नाम पङ्क्तौ किं कथयन् अस्ति अग्रे तत् सरलीकृत्य वदन् अस्मि। अनयोः द्वयोः स्थाने नाम ययोः द्वयोः स्थाने अत्र आदेशः भविष्यति, गुणादेशः, तौ द्वौ स्थानिनौ अत्र कौ इति चेत् कथयति अत्र अकारः ऋकारश्चेति द्वौ स्थानिनौ एवं वा न वा? नाम कृष्ण इत्यत्र विद्यमानः अकारः, परतः विद्यमानः ऋ वर्णः इति एतौ द्वौ स्थानिनौ स्तः इति।
तयोः स्थाने अग्रे किं किं भविष्यति, अपि च के के अत्र अन्येपि विशेषाः सन्ति, ते विशेषाः अस्माभिः अग्रिमे पाठे पठिष्यन्ते। अद्य तावत् अत्रैव वयम् अस्य विचारस्य अस्य पाठस्य समापनं कुर्मः। विचारस्तु अग्रे प्रवर्त्स्यति। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अत्सन्धिप्रकरणस्य अस्य तत्र 29 पाठः अथवा 29 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।